शोध समस्या निर्धारण के समय शोधार्थी को विषय के महत्व एवं उपादेयता के साथ अपनी योग्यता, प्रशिक्षण और समय, धन एवं शक्ति के अनुमानित व्यय का सूक्ष्म ज्ञान होना चाहिए। जानन्त्येव भवन्तः सामान्यतः वर्षत्रये त्रिषु वर्षेषु भवद्भिः शोधकार्यं सम्पादनीयं वर्तते। केनचित् तत्र एकः प्रश्नः अपि कृतः आसीत् यत् एम्फिल् इति यदि करिष्यामि तर्हि वर्षद्वये कर्तुं शक्यते वा इति। अवश्यं शक्यते, परन्तु तदर्थं पूर्वमेव अनुमतिः स्वीकर्तव्या भवति। शोधविभागस्य अनुमतिः स्वीकर्तव्या भवति। पुनः अत्र इदं वैशिष्ट्यं वर्तते, प्रायः येषां JRF नास्ति, जूनियर रिसर्च फेलोशिप येषां नास्ति, केवलं नेट् एव वर्तते, ये अन्यत्र यत्र क्वापि छात्रवृत्तिं न गृह्णन्ति तेभ्यः 10,000 रूप्यकाणि प्रायः छात्रवृत्तिरूपेण संस्थान केन्द्रीय संस्कृत विश्वविद्यालय पक्षतः प्रतिमासं दीयते, वर्षत्रयं दीयते। इदानीं प्रायः भवन्तः सर्वेपि प्राप्नुवन्तः सन्ति इति अहं ऊहयामि, कल्पयामि। अस्तु, प्रायः एकस्य शोधप्रबन्धस्य मुद्रणाय कियान् व्ययः भवेत् इति अपि अस्माभिः द्रष्टव्यं भवति। तद्विषये अपि क्वचित् चर्चां कुर्मः। फ्रंट पेज कथं भवेत्, पेज सेटिंग कथं भवेत्, फॉन्ट साइज किं भवेत्, मार्गदर्शकस्य नाम कुत्र भवेत्, विद्यालयस्य विश्वविद्यालयस्य एतत् कुत्र भवेत्, एवं तदानीं सबमिशन समये फीस कियत् भवति। अस्माकं तु अत्यल्पं वर्तते। सामान्य विश्वविद्यालयेषु 10,000 रूप्यकाणि, 20,000 रूप्यकाणि, 30,000 रूप्यकाणि दातव्यानि भवन्ति। अस्माकं सौभाग्यमस्ति, सर्वमपि 5,000 अभ्यन्तरे प्रायः समाप्यते। यद्वा भवतु, समयस्य, धनस्य, शक्तेश्च विषये तेन चिन्तनं करणीयं भवति। किम् एषा समस्या वर्षत्रये मया पूरयितुं समाधातुं शक्या वा, किम् अस्मिन् विषयविशेषे, शास्त्रविशेषे अहं सुप्रशिक्षितोऽस्मि, किं सुप्रशिक्षितः अस्मि वा, समयः अस्ति वा मम समीपे, धनम् अस्ति वा, शक्तिरस्ति वा इति एतद्विषये आदौ अनुसन्धाता चिन्तनं कुर्यात्। नो चेत् कदाचित् कष्टं भवति। उदाहरणार्थम् एकं विषयं स्वीकरोमि। तद्दिनेपि उक्तमासीत्, विषमपरिस्थितेः भारते विद्यमानेषु गुरुकुलेषु विषमपरिस्थितेः दुष्प्रभावस्य समीक्षात्मकम् अध्ययनम् इति यदि कश्चित् करोति, भारते गुरुकुलानि कति सन्ति, भारते विद्यमानानि राज्यानि सर्वाणि अनेन द्रष्टुं, शोधच्छात्रा द्रष्टुं शक्यन्ते वा, एतादृशाः प्रश्नाः भवन्ति। एकैकस्य राज्यस्य तदन्तर्गतेषु मण्डलेषु भ्रमणं करणीयं, ततः दत्तांशाः एकत्रीकर्तव्याः। केवलम् उत्तरभारतीयानामेव राज्यानाम् अनुसन्धानमपि कर्तुं क्लेशम् अनुभवति। एवमेव दाक्षिणात्यः दक्षिणभारते विद्यमानानां राज्यानामपि अनुसन्धानं कर्तुं क्लेशम् अनुभवति। यतः गुरुकुलानि प्रायः सर्वेषु मण्डलेषु वर्तन्ते। अतः अस्माभिः धनस्य, समयस्य, शक्तेश्च विषये आदौ चिन्तनं करणीयम्। तत्र एका कथा अस्ति। कुमारः कार्तिकेयः अनन्तरं गणेशः, शिवपार्वत्योः सुतौ सुब्रह्मण्यगणेशौ तत्र एकवारं संपूर्ण विश्वभ्रमणं कृत्वा यः आगच्छति सः एव उत्कृष्टः इति तत्र पार्वती परमेश्वरौ उक्तवन्तौ। द्वयोः सुतयोः समीपे एवम् उक्तवन्तौ, यः विश्वभ्रमणं कृत्वा आगच्छति सर्वादौ सः मे प्रियः इति, आवयोः प्रियः इति वा।
अथवा सः योग्यः इति। तदा कार्तिकेयः सुब्रह्मण्यः किं कृतवान्? प्रपञ्चपर्यटनाय झटिति गतवान्। परन्तु यः भगवान् गणेशः यः आसीत् सः पार्वती परमेश्वरौ परितः एव भ्रमणं कृतवान्। एकवारं परिभ्रमणं कृतवान्। परिक्रमा इति उच्यते किल, पार्वती परमेश्वरयोः एव परिक्रमां कृत्वा आगत्य साष्टाङ्गं नमस्कृत्य स्थितवान्। यतः जगतः पितरौ स्वतः जगतः मातापितृस्वरूपयोः स्व अभिभावकयोः नमस्कारेण प्रपञ्चपर्यटनमेव भवति इति। परन्तु सुब्रह्मण्यः सम्पूर्ण विश्वपर्यटनं कर्तुं गतवान् इति उच्यते। एतत्तु भगवतः गणेशस्य चातुर्यम् इति उच्यते। यद्वा भवतु, अत्र अनुसन्धातुः चातुर्यं प्रधानं भवति, शोधकार्य अनुसन्धानकार्य। अतः एतत् सर्वमपि तेन मनसि स्थापनीयं भवति। तर्हि अनुशीलनस्य पौनःपुन्येन अभ्यासस्यापि आवश्यकता भवति। विषयनिर्धारणावसरे किम् एषः विषयः मम सामर्थ्यानुरूपः वर्तते इति तेन चिन्तनीयं भवति। अतः एक ही बार में एक ही टॉपिक पर मैं रिसर्च करूंगा ऐसा कभी नहीं होगा। आपको बहुत विचार विमर्श करना होगा अपने मार्गदर्शक के साथ बैठ के। तर्हि 10 विषयाः स्वीक्रियन्ते चेत् 10सु क्वचित् एकः विषयः अन्तिमरूपेण निर्धारितः भवेत्। भवतां शोधसमस्या अन्तिमरूपेण निर्धारिता भवेत्। तदपि ग्यारण्टी नास्ति, विश्वासः नास्ति। क्वचित् मार्गदर्शकाः तान् सर्वान् निराकुर्युः। कदाचित् मार्गदर्शकाः यदि चतुराः भवन्ति, ते वदन्ति 25 विषयान् एकत्रीकृत्य आगच्छतु साहित्यशास्त्रे व्याकरणे। भवतः यत्र यत्र अभिरुचिः अस्ति तत्तादृशान् 25 संख्याकान् विचारान् आनयतु इति वदेत्। तदानीं भवता तत्र विषयाः सङ्गृहीतव्याः भवन्ति। तेषु कमप्येकं विषयं स्वीकृत्य अङ्गीकुर्यात्, अथवा तत्रैव परिष्कारं कृत्वा एवं शीर्षकं भवेत् इति वदेत्, अथवा शोधसमस्या एवं भवितुमर्हति। अतः शोधप्रस्तावः कथं लेखनीयः इति अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयेन उक्तमेव अस्ति। तद् अहं प्रदर्शयिष्यामि। सर्वैरपि इयमेव पद्धतिः आश्रयणीया वर्तते। यद्यपि एकैकस्य शास्त्रस्य एकैका परम्परा अथवा पद्धतिः भवितुमर्हति इति चर्चा कृता अस्ति, परन्तु त्रिपाठिवर्यैः एतद्विषये बहु उक्तम्, अग्रे बहुभिः विद्वद्भिः उच्यते। परन्तु एकैकस्य शास्त्रस्य एकैकस्मिन् शास्त्रे अनुसन्धानसम्पादनाय एकैका पद्धतिः, तस्य पद्धतेः क्रियान्वयनं सद्यः न भवेत्। तत् कदा भविष्यति प्रतीक्षायां स्मः। तावत्पर्यन्तं सामान्यरूपेण या पद्धतिः, अनुसन्धानपद्धतिः अस्ति, तन्नाम केन्द्रीयसंस्कृतविश्वविद्यालयस्य अधीनस्थाः शोधच्छात्राः सर्वे यां पद्धतिम् अनुसरेयुः, तां पद्धतिं तत्र मुद्रितरूपेण केन्द्रीयसंस्कृतविश्वविद्यालयेन प्रकाशितं वर्तते, अथवा केन्द्रीयसंस्कृतविश्वविद्यालयः तस्य प्रकाशनम् अकरोत्। तर्हि तद्विषये एकवारम् अस्माभिः चर्चा करणीया भवति। तर्हि भवन्तः क्रमशः मन्दं मन्दं यदा भवतां समयः भवति एवं कक्षा लिखन्तु। इदानीं लक्षणायाः विषये वा, ह्यः केनचित् उक्तमासीत्, लक्षणायाः विषये, ध्वनिविषये लक्षणायाः विषये उक्तमासीत्। तथा यदि भवताम् इतोपि परिकल्पना नागता अस्ति, नाम यदि परिकल्पना आगच्छति तदानीं प्राक्कल्पना भवति। परिकल्पना अथवा प्राक्कल्पना गेस् न भवति, परिकल्पना तु गेस् इति उच्यते। तर्हि भवतां बीजरूपेण वा भवतां मनसि भवतां शोधविषयः कीदृशः भवेत् इति परिकल्पना इदानीं भवति, तदानीं प्राक्कल्पनायाः निर्माणं सरलं भवति। अतः अद्य आरभ्य किञ्चित् किञ्चित् तद्विषयेपि चिन्तयन्तु। शास्त्रं तु निर्दिष्टमेव भवति। साहित्यशास्त्रज्ञः साहित्ये तत्रापि पुनः अन्तःशास्त्रीयम् अध्ययनं कर्तुम् इच्छति वा,
मल्टीडिसिप्लिनरी बहुविषयकम् अध्ययनं कर्तुं इच्छति वा, विशिष्टम् अध्ययनं कर्तुम् इच्छति वा, विमर्शनात्मकम् अध्ययनं कर्तुम् इच्छति वा, तुलनात्मकम् अध्ययनं कर्तुम् इच्छति वा, विश्लेषणात्मकम् अध्ययनं कर्तुम् इच्छति वा, मातृका सम्पादनं कर्तुम् इच्छति वा, अथवा व्यक्ति वृत्ताध्ययनं कर्तुम् इच्छति वा इति भवतां मनसि यदि एका परिकल्पना अस्ति तां परिकल्पनां लिपिबद्धरूपेण स्थापयन्तु। भवदीयां परिकल्पनां दृष्ट्वा अहं प्राक्कल्पनामपि सुखेन निर्मातुं प्रभवामि, अथवा अत्र दोषाः सन्ति एवं न भवेत् इत्यपि वक्तुं शक्नोमि। अतः यदि आवश्यकता अस्ति भवताम् अग्रे तु यदा पाठ्यक्रमपरिपूर्तेः परं भवताम् इदं कार्यं भवति, परन्तु तदानीं कुर्मः इति न चिन्तयन्तु। युद्धकाले शस्त्राभ्यासः न भवेत्। यस्तु क्रियावान् पुरुषस्य विद्वान् इति उच्यते किल। तर्हि शोधस्य प्रारूपम् इदानीं डिजाइन एतत्तु ये शिक्षाशास्त्रिणः सन्ति अत्र जो बीएड एमएड किए हैं उनको पता है कि 3rd चैप्टर जो है थीसिस में, उसमें 3rd चैप्टर में यही आता है। अन्यत्र तथा नास्ति। सामान्यतः प्रथमाध्याये एव एतत् सर्वमपि भवति। केशो शास्त्र विभागीयेषु, जो शास्त्र विभाग के हैं वो पहले अध्याय में ही ये सब कर देते हैं, मगर जो वैज्ञानिक शोध कहते हैं ये भी वैज्ञानिक शोध ही है, इसमें कोई अंतर नहीं है, कोई ये नहीं है। मैंने कहने के लिए तो वो वैज्ञानिक शोध है, ये तो शास्त्रीय शोध है। ऐसा 2 विभाग किए तो आधुनिक धारा में बीएड वाले और परंपरागत धारा में शास्त्र वाले अनुसंधान कार्य करते हैं। जो भी हो, शोध का प्रारूप जो है उसको व्यवस्थित रूप से आपको लिखना होगा 3य अध्याय में, 3रे अध्याय में। तो प्रथम अध्याय में ही शास्त्र विभाग वाले लिखते हैं, ऐसी परंपरा है। मकान या बिल्डिंग बनाने से पहले ही मकान का उद्देश्य, स्वरूप, संकल्पना, संरचना, सामग्री के स्रोत, संसाधन, अनुमानित व्यय, पूर्व पश्चात की जन प्रतिक्रियाएं, एतेषु विषयेषु, इन सब चीजों के बारे में वो सोचता है बिल्डिंग बनाने से पहले। तो एक इंजीनियर जैसे होते हैं ना, वैसे ही आपको, अब इंजीनियर गाइड है तो आप घर बनाने वाले होंगे, तो इंजीनियर खुद आके तो घर नहीं बनाते हैं, वैसे ही मार्गदर्शक भी खुद पीएचडी नहीं लिखते हैं, आपको ही लिखना है। पीएचडी में लिखना हो या जो कुछ भी काम करना है ये आप सबका है, आपका व्यक्तिगत काम है, इसमें गाइड कुछ नहीं करेंगे, याद रखिए, ठीक है। तो इसकी एक परिकल्पना होती है, जो भी भवन बनाते हैं उनको एक परिकल्पना होती है, उसका प्रारूप बनाते हैं, नमूना या प्रतिमान बना लेते हैं। वैसे ही आपको भी अपने शोध का प्रतिमान या नमूना स्पष्ट रूप से कितना खर्च होगा, इसकी सीमाएं क्या क्या है, लिमिटेशंस ऑफ द रिसर्च, वो सब आपको पहले ही तय करना होगा। एतत् सर्वमपि भवद्भिः आदावेव निर्धार्य तद्विषये अग्रे पदन्यासः कर्तव्यः। शोधार्थी भी इसी तरह अपनी योजना का एक आदर्श आधार तैयार कर लेता है। संकलित तथ्यों के विश्लेषण विवेचन से उसके बारे में सारा निर्णय कर लेता है। शोध प्रारूप वस्तुतः शोध के प्रारंभ से अंत तक की अभिकलित कार्य योजना है, जिसमें शोधार्थी की पूरी कार्य पद्धति दर्ज रहती है। पॉइंट टू पॉइंट भवान् यत्किमपि करोति अनुसंधाने तत्सर्वमपि तत्र आगच्छति। अनुसंधानस्य सीमा का, अनुसंधाने न्यादर्शः कः, न्यादर्शः नाम अत्र सैम्पलिंग इति उच्यते शास्त्र विभागे, शिक्षाशास्त्र विभागे। निर्दिष्ट विषयेपि निर्दिष्टं किमस्ति, इदानीं ध्वनौ स्वीकरोति चेत् ध्वनौ अपि किं प्रमाणेषु स्वीकरोति चेत् प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दः, अर्थापत्तिः, अनुपलब्धिः, तत्र प्रमाणानि सन्ति किल, 6 प्रमाणानि, 7, 8 भवतु। सामान्यतः 6 प्रमाणानि प्रसिद्धानि, तेषु किं प्रमाणम् आश्रित्य भवान् अध्ययनं करोति इति भवता वक्तव्यं भवति। एवमेव शाब्दबोधम् आश्रित्य यदि अनुसन्धानकार्यं करोति तर्हि शाब्दबोधेषु किं वैयाकरणमतं स्वीकरोति चेत् धात्वर्थमुख्यविशेषिक शाब्दबोध। एवमेव नैयायिकानां मतं स्वीकरोति चेत् प्रथमान्तार्थमुख्यविशेषिक शाब्दबोधः। एवमेव मीमांसकानां मतं स्वीकरोति चेत् भावना। तर्हि एवं भवता न्यादर्शः निर्धारणीयः भवति।
तत्र न्यादर्शेषु क्लस्टरिंग सैम्पलिंग इत्यादि गुच्छ न्यादर्शः एकीकृत न्यादर्शः एवं बहवः प्रकाराः सन्ति। एतत् सर्वं शास्त्रे आगच्छति। सरलरूपेण वक्तव्यं चेत् षट्सु प्रमाणेषु भवान् किं स्वीकरोति अथवा बहुषु अलङ्कारेषु भवान् कस्मिन् अलङ्कारे अनुसन्धानं कर्तुम् इच्छति। सर्वेषाम् अलङ्काराणां विषये अध्ययनं न भवति। साधर्म्य मूलाः वैधर्म्य मूलाः इति अलङ्कारेषु बहवः भेदाः भवन्ति खलु। तद्वदेव विषयेष्वपि बहवः प्रकाराः भवन्ति। तत्र भवता एकः विषयः केन्द्रीकृत्य निर्धारणीयः भवति। तत्सर्वमपि भवता प्रारम्भे एव वक्तव्यं। मया अस्मिन् शास्त्रे अस्मिन् खण्डे अस्मिन् अध्याये एनं विषयं स्वीकृत्य विस्तरेण प्रतिपादयामि, विस्तरेण अनुसन्धानकार्यं करिष्यामि, किमपि नूतनं तथ्यं लोकाय अर्पयामि इति तेन शपथः कर्तव्यः भवति। शोध प्रारूप से ही विषय की तार्किक समस्या का संकेत मिलता है। सच्चाई यह भी है कि शोध प्रारूप कोई अलादीन का चिराग नहीं है। तमाम गुणवत्ताओं के साथ ऐसा भी नहीं मान लेना चाहिए कि शोध प्रारूप कोई व्यास रचित जय काव्य है, जो कहीं है वह यहाँ है, जो यहाँ नहीं है वह ऐसा श्लोक होता है। शोध प्रारूप असल अर्थ में आत्म संयम की एक कुंजी है। कभी कभी कोई ताला इस कुंजी से नहीं खुल सकता है, इसलिए इसे प्रारूप कहा जाता है। प्राप्त बोध, अनुभव एवं संदर्भ के सहारे बनाई गई यह कार्य योजना पूरे शोध के लिए पर्याप्त हो ही जाएगी, यह भी आवश्यक नहीं है। देश काल पात्र के अनुसार कार्य प्रगति के दौरान कभी कभी लक्षित उद्देश्य की प्राप्ति हेतु उस निर्धारित प्रारूप से इतर भी जान पड़ जा सकता है। ऐसी स्थिति में किसी शोधार्थी अस्तु अत्र कथनस्य इदमेव तात्पर्यं भवति। यदि हास्ति तदन्यत्र यन्ने हास्ति न तत् क्वचित् इति उच्यते किल महाभारते। तद्वत् नास्ति भवतः। अत्र विद्यमानम् अन्यत्र नास्ति, अन्यत्र विद्यमानं सर्वम् अत्र अस्ति इति। संस्थाप्य गच्छन्ति। एकक्षणम्। एवमपि नास्ति, इदमपि भवद्भिः ज्ञातव्यं भवति। तर्हि यदा शोधसमस्यायाः चयनात् परं शोधप्रारूपस्य निर्धारणात् परमपि समस्याः न भवन्ति इति वक्तुमेव न शक्यते। उदाहरणार्थं जैसे हिंदी में कहते हैं ना, सब गुड़ गोबर हो गया, एवमपि भवितुमर्हति। तर्हि यदा फील्ड वर्क अथवा क्षेत्रकार्यम् आरभते शोधच्छात्रः तदानीम् एतादृशी अपि समस्या पुरतः आयाति। अथवा भवन निर्माणावसरेपि एतादृशी समस्या आगच्छति। प्राकृतिक विकोपाः यदा भवन्ति तदानीं तद् भवन निर्मातुः हस्तगतं नास्ति, किं भविष्यति। अतः एतद्विषये सामान्यरूपेणैव वक्तुं शक्यते, किमपि इदमित्थम् इति वक्तुं न शक्यते। पुनश्च कदाचित् भवनस्य निर्माणावसरे अट्टत्रयोपेतम् अहं निर्मास्यामि इति चिन्तयति, परन्तु तावद् न शक्यते। तर्हि यदा अस्माभिः अनुसन्धानकार्यं सम्पाद्यते तदानीं लिमिटेशन्स् अपि अस्माभिः स्थापनीयं भवति। एतावदेव। अतः क्वचित् एतादृशी अपि समस्या अनुसन्धानसन्दर्भे आयाति। एतद्विषये यदा प्रश्नोत्तरं भवति तदानीं वयं चर्चां कर्तुं शक्नुमः। सामग्री संकलनम, डाटा कलेक्शन इति यदुच्यते, किसी शोध कार्य के प्राथमिक
उद्यमों में सर्वाधिक महत्वपूर्ण सामग्री संकलन का काम होता है। विषय वस्तु से संबंधित तथ्यों के संकलन की सावधानी और विश्वसनीयता ही किसी शोध कार्य को उत्कर्ष एवं महत्ता देती है। इसमें शोधार्थी की निष्ठा का बड़ा महत्व होता है। सामग्री संकलन को मुख्यतः दो भागों में विभाजित किया जाता है। सामग्री संकलनस्य प्रकारद्वयम् उच्यते। प्राथमिक स्रोतांसी, गौण स्रोतांसी इति, प्राइमरी सोर्स एंड सेकेंडरी सोर्स इति। प्रायः मया द्वितीय दिने वा तृतीय दिने उक्तमस्ति। प्राथमिक स्रोतांसी यानि वर्तन्ते प्राइमरी सोर्सेस तत्तु अत्यन्तं प्रधानानि भवन्ति। ये याः सामग्र्यः शोध समस्यया प्रत्यक्ष रूपेण संबद्धाः सन्ति ताः सर्वाः सामग्र्यः प्राथमिक सामग्र्यः अथवा प्रधान सामग्र्यः इति कथ्यन्ते। शोध समस्यया संबद्धाः पूरकाः याः सामग्र्यः वर्तन्ते ताः गौण सामग्र्यः इति वर्तन्ते उच्यन्ते। ऑब्जर्वेशन, निरीक्षणं, सर्वेक्षणं, प्रश्नावल्याः निर्माणं, अनुसूचीनां निर्माणं, साक्षात्कारः, रुच्याविष्कारिका, निर्धारणमापनी इत्यादि इत्यादीनि यानि उपकरणानि सन्ति अथवा स्रोतांसि सन्ति, एतानि स्रोतांसि अथवा उपकरणानि प्राथमिक स्रोतांसि अथवा उपकरणानि इति कथ्यन्ते। पुनः इंटरनेट, पत्राणि, पत्रिकाः, समाचारपत्रं, पुस्तकानि, सर्वेक्षणं, वार्षिक प्रतिवेदनं, रिपोर्ट्स, सर्वकारीय अभिलेखाः, एतत् सर्वमपि, पुस्तकालयः, संग्रहालयः, एतत् सर्वमपि द्वितीय सामग्री अथवा गौण सामग्री इति उच्यते। एवञ्च प्राथमिक स्रोतोभ्यः गौण स्रोतोभ्यश्च शोधच्छात्रः दत्तांशान् एकत्रीकरोति, विषयान्, प्रकृत शोध संबद्धान् विचारान् एकत्रीकरोति। संकलितानां तथ्यानां विश्लेषणं व्याख्यायति। विभिन्नैः विधिभिः विभिन्नानाम् उपकरणानां साहाय्येन च स्वशोध समस्या संबद्धानि तथ्यानि एकत्रीकृत्य व्यवस्थितरूपेण तस्य एकत्रीकृतस्य दत्तांशस्य अथवा विचारस्य विश्लेषणं करोति। विश्लेषणं व्याख्यानं च करोति अनुसन्धाता। इदानीं प्रश्नः भवति, तत्र प्रधानः विश्लेषणं तु सर्वत्र भवति, वर्णनं तु सर्वत्र भवति, प्रधानतः सः किं करोति? विमर्शं करोति वा? द्वयोः पदार्थयोः तुलनां करोति वा इति प्रश्नः भवति। यदि तुलनां करोति तर्हि तुलनात्मकविधिः इति कर्तव्यं भवति। उदाहरणार्थं अलङ्काराणां विषये जगन्नाथपण्डित अप्पय्य दीक्षितयोः तुलनात्मकम् अध्ययनम् इति केनचित् कृतमेव स्यात् कदाचित्। शब्दालङ्काराणां विषये मम्मट दर्पणकारयोः तुलनात्मकम् अध्ययनम् एवं किमपि सः स्वीकुर्यात्। सः किं स्वीकरोति इति तदा तस्य विषयचयनात् परमेव वक्तुं शक्यते, इदानीं वक्तुं न शक्यते। अथवा विश्लेषणात्मकम् अध्ययनम् इत्यपि भवितुम् अर्हति। सामान्यतः सूत्राणि संश्लेषणात्मक भाषायां लिख्यन्ते, भाष्याणि विश्लेषणात्मक भाषायां, ततोपि टीकाः, व्याख्याः याः भवन्ति तासां भाषा विश्लेषणात्मिका भवति। अस्तु, एवमेव विमर्शात्मकं, विमर्शात्मके किं भवति? क्रिटिकल स्टडी यत्र भवति तत्र गुणैः सह दोषाः अपि बहिरायन्ते। एवञ्च गुणदोष विवेचनं भवति विमर्शनात्मके अध्ययने। एवञ्च एकस्यैव निर्दिष्टस्य पदार्थस्य अथवा विचारस्य विस्तरेण प्रतिपादनं भवति विश्लेषणात्मकविधौ। द्वयोः पदार्थयोः अथवा अधिकाधिकानां पदार्थानां मध्ये यदि तुलना क्रियते विभिन्नान् बिन्दून् आश्रित्य, तर्हि तुलना विधिः इति कथ्यते। तुलना विधौ भवन्तः जानन्ति, अनेन ग्रन्थकारेण कः विधिः आश्रितः, अपरेण ग्रन्थकारेण कः विधिः आश्रितः, अनेन ग्रन्थकारेण कति लक्षणानि उक्तानि, अपरेण कति उक्तानि, अनेन के दृष्टान्ताः प्रतिपादिताः, अनेन कति दृष्टान्ताः प्रतिपादिताः, एवं कर्तुं शक्यते।
इदानीम् उदाहरणार्थं तौलनिकमध्ययनमिति निम्बार्कमते द्वैताद्वैतदर्शने केनचित् अनुसन्धानकार्यं करणीयं वर्तते इति उक्तवान्। इदानीं शङ्कराचार्याः ब्रह्मसूत्राणां संख्या 55,500 इति कथयन्ति। तर्हि निम्बार्काचार्याः क्वचित् अग्रे अधिकमपि उक्तवन्तः स्युः, 564 वा किमपि उक्तवन्तः स्युः, तर्हि द्रष्टुं शक्यते। अनन्तरम् उपनिषदां संख्या कति अस्ति तदपि दशोपनिषदां तत्र भाष्याणि आचार्यैः शङ्कराचार्यैः लिखितानि, अन्यैः 12 संख्याकानि भाष्याणि सन्ति इति वदन्ति, अन्यैः उक्तानि प्रतिपादितानि सन्ति, अन्य केचन 800 उपनिषदः सन्ति, 108 उपनिषद है। तो तुलना कर सकते हैं आप लोग, दो ग्रंथकारों के बीच में, दो सिद्धांतों के बीच में, दो विधियों के बीच में हो सकता है, दोनों की परिभाषाओं के ऊपर भी आप तुलना कर सकते हैं। अतः तुलनात्मकम् अध्ययनं वा विमर्शनात्मकम् अध्ययनं वा यद्वा करोति तत्सर्वमपि आगच्छति 4th चैप्टर मध्ये प्रधानतया आगच्छति। शास्त्रविभागे 3य अध्याये प्रायः तस्य प्रवेशः भवति। विधेः विश्लेषणं, स्वीकृतविधेः विश्लेषणम् अथवा प्रयोगः, प्रयोगात्मकविधिः स्वीकृतः चेत् एक्स्पेरिमेंट इति यदुच्यते तत्सर्वमपि 4th चैप्टर मध्ये एव भवति। 5मे अध्याये प्रतिवेदनस्य अथवा निष्कर्षस्य सारांशस्य च प्रतिपादनं भवति, सम्पूर्णस्यापि शोधप्रबन्धस्य। शोधप्रतिवेदनं, फाइनल सिनॉप्सिस, शोधप्रबन्धलेखनं च इति। शोधप्रबन्धस्य लेखनं कथं करणीयं प्रैक्टिकली इति अहम् अग्रे तद्विषये वक्ष्यामि। अद्य वृष्टिः अपि अस्ति, कार्यान्तरेपि अहं संवृत्तः नाम संलग्नः अस्मि। भवतामपि अद्य बहूनि कार्याणि स्युरेव, अतः अत्रैव कक्षाम् अहं परिसमापयामि।